नमः सर्वेभ्यः। गतकक्षायाम् अस्माभिः प्रकृतिभावप्रकरणम् आरब्धम्। प्रकृतिभावे तत्र कानिचन सूत्राणि पठितानि, इतोपि पठनीयानि सन्ति। अद्य पठामः। प्रथमं सूत्रं सर्वत्र विभाषा गोः इति सूत्रं पठितं। तेन सूत्रेण गो इति शब्दस्य अनन्तरं यदि ह्रस्व अकारान्तशब्दः आयाति चेत् तत्र विकल्पेन प्रकृतिभावः भवति। ततः अवङ् आदेशे इत्यादिकं दृष्टम्। इन्द्रशब्दविषये अपि अवङ् आदेशः विकल्पेन नित्यं भवति। ततः अस्माभिः प्लुतसंज्ञा पठिता। प्लुतसंज्ञा कस्य भवति इति चेत् यदि दूरात् कश्चन आह्वयति यस्य नाम तस्य नामनि यदि अन्तिमः स्वरः वर्तते तस्य अन्तिमस्वरस्य विकल्पेन प्लुतसंज्ञा भवति। उदाहरणं कृष्ण आगच्छ कृष्ण, अत्र कृष्ण नकार उत्तरीयः अकारः तस्य विकल्पेन प्लुतसंज्ञा भवति। प्लुतसंज्ञायाः फलं किम् इति चेत् प्लुतप्रगृह्य अचिनित्यम्। अनेन सूत्रेण यस्य प्लुतसंज्ञा ततः यदि अच् परिवर्तते चेत् नित्यं प्रकृतिभावः इति अर्थः। अस्मिन्नेव सूत्रे प्रगृह्य इति नाम आगतं चेत् तस्य कः अर्थः उच्यते? ईदुदे द्विवचनं प्रगृह्यं। द्विवचनान्तशब्दः वर्तते, यदि तस्य अन्ते ईत् ऊत् तथा एत् वर्तते तस्य प्रगृह्य इति संज्ञा भवति। प्लुतसंज्ञायाः तथा प्रगृह्यसंज्ञायाः फलं किं चेत् सूत्रमस्ति प्लुतप्रगृह्य अचिनित्यं नित्यं प्रकृतिभावः भवति इति अर्थः। अस्तु, ततः पुनः अपरं सूत्रं वर्तते येन पुनः प्रगृह्यसंज्ञा भवति। द्विवचनान्त दीर्घ इकारस्य द्विवचनान्त दीर्घ उकारस्य द्विवचनान्त एकारस्य तु प्रगृह्यसंज्ञा भवति एव, किन्तु अदस् शब्द संबंधी मकार उत्तर दीर्घ अकार यदि दीर्घ इकार यदि अस्ति, मकार उत्तर यदि दीर्घ उकारः इकारः तथा उकारः अस्ति चेत् तस्य अपि प्रगृह्यसंज्ञा भवति। उदाहरणद्वयम् अत्र प्रदर्शितम्। अमी अमी इति अदस् शब्द, मकारः अपि अस्ति, मकार उत्तर दीर्घ इकारः अस्ति, सः द्विवचनान्त स्यात् अथवा बहुवचनान्त स्यात् तथा किमपि अत्र न उक्तम्। अत्र कोऽपि भवितुम् अर्हति प्रगृह्यसंज्ञक, किन्तु किम् अदस् शब्द संबंधी स्यात् मकार उत्तर दीर्घ इकार स्यात् तथा उक्तम्। तथा अमू इत्यत्रापि इदं सूत्रं प्रवर्तते। कथम् अदस् शब्द वर्तते? अदस् शब्दे अपि मकार उत्तर दीर्घ उकारः अस्ति इति कृत्वा तत्र तस्य प्रगृह्य इति संज्ञा भवति। अस्तु, ततः अनन्तरं नूतनं सूत्रम् अस्ति। निपातसंज्ञा विधायकं सूत्रम् अस्माभिः पठितम् आसीत्। चादयो असत्वे इति। अस्माभिः द्रव्य इति शब्दस्य अर्थः पूर्वम् उपसर्गः क्रियायोगे इत्यत्र पठितः आसीत्। भुवादयो धातवः, तस्मिन् सूत्रे द्रव्यस्य अर्थः पठितः आसीत्। अद्रव्यार्थाः चादयः निपाताः स्युः। चादयः इति उक्तं। चादयः नाम किं? चादि गणः। सः गणः कस्मिन् पृष्ठे वर्तते तद् भवन्तः जानन्ति एव। सर्वेषां पृष्ठसङ्ख्या भिन्ना भिन्ना इति कृत्वा भवन्तः जानन्ति। अव्ययभाव अव्ययप्रकरणे चादिगणः वर्तते, तथा स्मरन्तु तावदेव। सुबन्तप्रकरणानन्तरम् एकं प्रकरणं भवति अव्ययप्रकरणं, तत्र चादिगणः प्रवर्तते। अस्तु, चादिगणे यः
अद्रव्यार्थ वर्तते तस्य निपात इति संज्ञा भवति इति अर्थः। अस्तु, पुनः प्रादिगण अपि वर्तते, प्र परा अप सम अनु अव इत्यादिकं, तस्य अपि निपात इति संज्ञा भवति इति अर्थः। नाम चादिगणस्यापि निपात संज्ञा चादयो सत्वे इति सूत्रेण भवति, प्रादिगणस्यापि निपात संज्ञा प्रादयः इति सूत्रेण भवति। निपात संज्ञा किमर्थं तत्र कृता इति प्रश्नश्चेत् अग्रिमं सूत्रम् अस्ति, निपात एका जनां इति। अस्य को अर्थः इति चेत् एकः अच् निपात आङ् वर्जः प्रगृह्य स्यात्। नाम यस्य निपात संज्ञा वर्तते, निपात संज्ञा कस्य कस्य वर्तते, चादिगणे पठ्यमानाः ये ये शब्दाः सन्ति तथा च प्रादिगणे पठ्यमानाः ये ये शब्दाः सन्ति तेषु केवल एक अच् यस्य शब्दस्य वर्तते, येषु येषु शब्देषु केवल एक एव स्वरः वर्तते। उदाहरणार्थं च, अ, ह इत्यादि शब्दाः, इ, उ इत्यादि शब्दाः, तेषां किं संज्ञा भवति इति चेत् प्रगृह्य संज्ञा भवति। पश्यन्तु अधुना प्रगृह्य संज्ञा केन केन क्रियते। इदुदे द्विवचनं प्रगृह्यम् इति एकं सूत्रं, प्रगृह्य संज्ञां विदधाति। द्वितीयं सूत्रं किमासीत्, अदसो मात् इति द्वितीयं सूत्रं यत् प्रगृह्य संज्ञां विदधाति। इदं तृतीयं सूत्रं, निपात एका जनां। इदं सूत्रं कस्य प्रगृह्य संज्ञां विदधाति, यस्य पूर्वं निपात संज्ञा वर्तते। नाम निपात संज्ञा कस्य कस्य अस्ति, चादयो सत्वे चादिगणे पठ्यमानाः अद्रव्यार्थक ये शब्दाः सन्ति तेषां निपात संज्ञा। चादिगणं स्मरन्तु तावदेव, तथा प्रादिगणं स्मरन्तु तावदेव, तेषां निपात संज्ञा। तेषु अपि निपात संज्ञकेषु येषु येषु शब्देषु केवल एक एव स्वरः वर्तते, तेषां शब्दानां प्रगृह्य संज्ञा भवति। उदाहरणं किम् अस्ति इति चेत्, इ इन्द्रः इति। इ अयम् इकारः कस्मिन् गणे पठ्यते, चादिगणे पठ्यते उत प्रादिगणे पठ्यते। प्रादिगणे तु नास्ति, प्रपरापसमानो अवनिस् निर्दुस् दुर्वि आङ्नि अधि अपि अति सूत् अभिप्रति परिउप, इकार तु नास्ति। नाम कस्मिन् गणे पठ्यते, चादिगणे पठ्यते, न तु प्रादिगणे। अस्तु, तस्मिन् एक एव अच् अस्ति वा, एक एव अच् अस्ति, इकार मध्ये एक एव स्वरः विद्यते। अस्तु, पुनः सः आङ् वर्जः अस्ति वा, तत्र आङ् नास्ति खलु, इकार इत्यस्मिन् शब्दे आङ् नास्ति। आङ् इति कदाचित् उपसर्गे अपि पठ्यते, प्रादिगणे अपि पठ्यते आङ्, चादिगणे अपि पठ्यते आकृतिगणेन, ठीक है। तो अभी इकार में तो आङ् नहीं है, तो आङ् वर्जः अपि इकारः अस्ति इति कृत्वा तस्य प्रगृह्य संज्ञा भवति। अस्तु, प्रगृह्य संज्ञायाः फलं किम्, यस्य यस्य प्रगृह्य संज्ञा कृता तस्य कृते अस्माभिः एकं सूत्रं पठितं, यस्य प्लुत संज्ञा अस्ति, यस्य प्रगृह्य संज्ञा अस्ति, तस्य नित्यं प्रकृतिभावः भवति, नाम सन्धिकार्यं न भविष्यति। अस्तु, चेत् अस्य इ इन्द्रः इत्यत्र कोऽपि सन्धिप्रकारः न भवितुम् अर्हति। अवगतम्? इ इन्द्रः, तथैव उ उमेशः, उ अच्छा, तो ए उमेश है, इस अर्थ में उकार का प्रयोग हुआ। तो उकार भी एक अच है जिसमें आंग नहीं है, हाँ, तो इसके कारण उसकी प्रगृह्य संज्ञा हुई। प्रगृह्य संज्ञा का फल क्या है, प्लुत प्रगृह्या अचि नित्यं, नित्यं प्रकृति भावः, तत्र संधि कार्यं न भविष्यति इति अर्थः। एतावता स्पष्टम्। अस्तु, अधुना एतत् आङ् वर्जः इति शब्दप्रयोगः कृतः।
सः किमर्थं कृतः तस्मिन् विषये किञ्चित् बोधयामि। निपात एका जनाङ् इति सूत्रं वयं पठ्यमानाः पठन्तः स्मः। अत्र आङ्वर्जः इति उक्तं। सूत्रार्थे यदि भवन्तः पुस्तकम् उद्घाट्य पश्यन्ति तत्र आङ्वर्जः इति शब्दप्रयोगः दृश्यते। अहं दर्शयामि पुनः। अत्र एकोच् निपात आङ्वर्जः इति सूत्रार्थः आसीत्। अस्तु, तद्विषये एव उच्यते। अत्र आङ्वर्जः इति उक्तम्। आङ् इति प्रादिगणे अपि तथा च चादिगणे अपि पठ्यते। द्वौ अपि क्रमशः प्रादयः तथा चादयो सत्वे इति सूत्रेण निपातसंज्ञकौ भवतः। तेषां निपातसंज्ञा भवति। कस्य? आङ् इत्यस्य निपातसंज्ञा भवति। यदि सः आङ् प्रादिगणे अस्ति चेत् प्रादयः इति सूत्रेण तस्य निपातसंज्ञा। यदि सः चादिगणे पठ्यते चेत् चादयो सत्वे इति सूत्रेण तस्य निपातसंज्ञा अस्ति। अस्तु, अधुना प्रश्नः किम्? आङ् इत्यत्र ङ् इत्यस्य इत्संज्ञा वर्तते। इत्संज्ञा नाम किम्? अस्माभिः पठितं। केन इत्संज्ञा भवति? प्रथमं सूत्रं स्मर्यते वा संज्ञाप्रकरणस्य? हलन्त्यम् इति सूत्रम्। उपदेशे अन्ते अन्त्यः यः इत्, अन्त्यः यः वर्णः तस्य इत् संज्ञा भवति। उपदेशे इत् स्यात्, अन्तिमः हल् तस्य इत् संज्ञा भवति। आङ् इत्यत्र अन्तिमः हल् कः? ङ् इति, तस्य इत् संज्ञा भवति हलन्त्यम् इति सूत्रेण। यस्य इत् संज्ञा भवति तस्य फलं किम्? तस्य लोपः इति सूत्रेण यस्य यस्य इत् संज्ञा भवति तस्य लोपः भवति। चेत् किम् अवशिष्यते? आ इति अवशिष्यते। अधुना यदा तत्र आकार अवशिष्यते सः आकारः प्रादिगणस्थः ग्राह्यः उत चादिगणस्थः? यदा तत्र ङ्गकार एव नास्ति तदा किञ्चित् कन्फ्यूजन् भवति खलु। चेत् अत्र पुनः उच्यते आङ्वर्जः। तद्विषये किञ्चित् इतोपि। चादिगणस्थः यः आङ् वर्तते सः अङ्गित् वर्तते, तस्य गित् संज्ञा नास्ति। चादिगणे पठ्यमानः यः आङ् सः अङ्गित् अस्ति, तस्य इत् संज्ञा न भवति। किन्तु प्रादिगणस्थः यः आङ् वर्तते तस्य गित् संज्ञा तु अस्ति। इति चेत् कस्मिन्नपि यत्र कुत्र अयम् आकारः आयाति तत्र सः गित् अस्ति उत अङ्गित् अस्ति इति कथं ज्ञातव्यम् इति प्रश्नः। अवगतं वा? प्रश्नः अवगतः वा? हिंदी में बताता हूँ। जब आंग का प्रयोग होगा ना, प्रयोग करते समय हमेशा इत संज्ञा करके तस्य लोप करके प्रयोग होगा, ठीक है। तब जब प्रयोग करेंगे हम तब आ इतने शब्द का ही प्रयोग करेंगे। तो हमें केवल आ इति शब्द का प्रयोग करेंगे तो वो उसमें समझ में कैसे आएगा कि ये गीत है कि अंगीत है। जैसे मतलब इसकी इत संज्ञा है उत न है, नहीं है ना, तो कैसे समझ में आएगा? तो उसके लिए उन्होंने एक पद्य दिया है, श्लोक दिया है। वो बोलते हैं वाक्य स्मरणयोः अंगीत अन्यत्र गीत। अभी वाक्य और स्मरण इन दो अर्थों में ये जो आंग आएगा ना उसकी गीत संज्ञा नहीं होगी, इत संज्ञा नहीं होगी, क्षम्यतां। लेकिन अन्यत्र दूसरे अर्थों में आंग इसमें जो विद्यमान अंग है उसकी इत संज्ञा हो जाएगी, ऐसा अर्थ, ठीक है। अन्यत्र मतलब क्या?
ये थोड़ा क्लिष्ट सूत्र है। हाँ, ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातं गीतं विद्यात् वाक्यस्मरणयोरङ्गीत् इति। तत्र ईषद् इति एकः अर्थः। ईषद् इत्यस्य कः अर्थः? अल्पः इति। क्रियायोगे नाम किं? क्रियया सह यस्य योगः वर्तते इति सरलः। मर्यादार्थे मर्यादा तु भवन्तः जानन्ति। अभिविद्ये इत्येषु अर्थेषु इति चत्वारः अर्थाः सन्ति। कस्य? आङ् इत्यस्य। आङ् इति पदस्य ईषद इत्यपि अर्थः भवति, क्रियायोगः अपि अर्थः भवति, मर्यादा इति अपि अर्थः भवति, अभिरुचि इति अपि अर्थः भवति। एतेषु अर्थेषु यदि आङ् उपयुज्यते चेत् तस्य का संज्ञा भवति? ङित् नाम तस्य ङ इत्यस्य इत् संज्ञा भवति। इतोपि अर्थद्वयम् अस्ति, वाक्य तथा स्मरण। तत्र तु तस्य इत् संज्ञा न भवति इति तेषाम् अभिप्रायः। अवगतम्? अस्तु। वाक्यार्थे आङ् इत्यस्य तैः उदाहरणं प्रदत्तम्। एवं नु मन्यसे। अत्र वाक्यम् इत्यस्मिन् अर्थे आ इति शब्दप्रयोगः कृतः। एवं नु मन्यसे, तो ऐसा मानते हो तो ऐसा वाक्य बनाया उन्होंने। उस वाक्य अर्थ में उन्होंने आ इति शब्द का प्रयोग किया। और एवं किल तत्, ओ ऐसा है क्या, ऐसा स्मरण अर्थ में उन्होंने इस अव्यय मतलब शब्द का उन्होंने प्रयोग किया। तो उनमें इसकी भी गित् संज्ञा नहीं है। इत्यस्यापि गित् संज्ञा नास्ति। तावदेव उक्तम्। एवं नु मन्यसे इत्यत्र आङ् तथा अङ्गित् गित् संज्ञको न मन्यते। अतः तस्य अगित्वात् निपात संज्ञा भवति। यस्य यस्य निपात संज्ञा भवति तस्य फलं किं? प्रकृतिभावः। अत्र वस्तुतः यदि अस्य गित् संज्ञा अस्ति चेत् तत्र सन्धिकार्यं प्रचलति, किन्तु अत्र गित् अयम् आङ् गित् संज्ञकः नास्ति इति कृत्वा तत्र कदापि सन्धिकार्यं न भविष्यति इति तस्य अर्थः। यदि एतद् गच्छति चेत् त्यजन्तु, तस्य अधिको विचारः मास्तु। विपरीतम् उदाहरणम् अधुना दास्यामि। इति वाक्ये अर्थे यदि प्रयुक्तः चेत् सन्धिकार्यं न भविष्यति, प्रकृतिभावः भविष्यति। इति स्मरणार्थे यदि प्रयुज्यते चेत् तस्य अपि इत् संज्ञा नास्ति, तत्रापि निपात संज्ञा नास्ति इति कृत्वा तत्र प्रकृतिभावः न भविष्यति। चेत् विपरीतम् उदाहरणम् अधुना प्रदास्यामि। इति शब्दस्य यदि ईषद् इति अर्थः भवति चेत् तत्र सः आङ् गित् संज्ञकः भवति। गित् संज्ञकः भवति इति कृत्वा तत्र तस्य निपात संज्ञा न भविष्यति। निपात संज्ञा नास्ति इति कृत्वा प्रकृतिभावः अपि न। नाम किं भविष्यति? सन्धिकार्यं भविष्यति। उदाहरणं किम्? प्लस् उष्णम्। प्लस् उष्णं किं भविष्यति? सन्धिकार्यं भूत्वा उष्णम् इति। तत्र यः प्रयुक्तः सः वाक्यार्थे अपि नास्ति, स्मरणार्थे अपि नास्ति। सः आकारः ईषदर्थे अस्ति। ईषदर्थे यदा यदा आङ् प्रयुज्यते तस्य गित् संज्ञा न भवति। गित् संज्ञा न भवति इति कृत्वा निपात संज्ञा न, निपात संज्ञा न इति कृत्वा प्रकृतिभावः न भवति इति अर्थः। चेत् ओष्णम् इति रूपम् अभूत्। ठीक है, ये तो प्रति उदाहरण बोलते हैं इनको प्रति उदाहरण बोलेंगे। ठीक है, इतना आया समझ में सूत्र। ये थोड़ा पूरे प्रकरण में यही जरा क्लिष्ट लगता है क्योंकि उसके बहुत सारे अर्थ है आंग के। ठीक है, अभी सिंपल वाला सूत्र ओत। ओत इति सरलम सूत्रम, अतीव सरलम। ओत अस्तु। ओत अंतः निपातः प्रगृह्यः स्यात् इति अर्थः। निपातः संज्ञा कस्य कस्य भवति? सूत्रद्वयम् अस्माभिः पठितं। चादिगणस्य
निपातसंज्ञा भवति, प्रादिगणस्यापि निपात। चादिगणस्य निपातसंज्ञाविधायकं सूत्रं किम्? चादयो छादयो सत्त्वे असत्त्वे इति एकं। सत्त्वे तथा च प्रादिगणस्य प्रादयः सूत्रद्वयम्। एताभ्यां सूत्राभ्यां निपातसंज्ञा क्रियते। निपातेषु यस्य अन्ते ओकारः विद्यते, उदाहरणं किम्? अहो इति। अहो इत्यत्र निपातसंज्ञा अस्ति तस्य, अहो इति शब्दस्य। चादयो सत्त्वे इति सूत्रेण तस्य निपातसंज्ञा भवति। निपातसंज्ञकेषु अपि तस्य अन्ते ओकारः विद्यते। ओकारात् अनन्तरं यदि अच् वर्तते चेत् तत्र किं कर्तव्यं? प्रगृह्यसंज्ञा कर्तव्या। चेत् अहो इति शब्दस्य प्रगृह्यसंज्ञा अपि अस्ति। प्रगृह्यसंज्ञायाः फलं किम्? यस्य यस्य प्रगृह्यसंज्ञा तस्य तस्य लितप्रगृह्या अचिनित्यं, तेन नित्यप्रकृतिभावः, तत्र सन्धिकार्यं न भविष्यति। अन्यथा किं रूपं भविष्यति यदि सन्धिकार्यं कुर्मश्चेत्? अहो ईश इत्यत्र यचो यवा याव इत्यादिकं भवितुम् अर्हति, किन्तु अनेन सूत्रेण तद् वार्यते, नित्यं प्रकृतिभावः भवति। अवगतं? सरलमस्ति एतत्। अधुना अग्रिमं सूत्रं। सम्बुद्धौ शाकल्यस्य तावनार्षे इति अग्रिमं सूत्रम्। अस्य कः अर्थः? उच्यते सम्बुद्धिनिमित्तकः यः ओकारः विद्यते सः विकल्पेन तस्य का संज्ञा करणीया? प्रगृह्य इति संज्ञा करणीया। किन्तु कदा? अवैदिके इतौ परे। यदि अवैदिक इत नाम इति शब्दः यदि परे वर्तते, इतौ इति सप्तमी विभक्ति एकवचनं। हरि शब्दस्य सप्तमी एकवचनं किम्? हरौ इति। तथैव इति अयं शब्दः वर्तते, तस्य यदि डिक्लेरेशन् कुर्मः चेत् इतौ इति सप्तमी। सप्तमी विभक्ति यदा सूत्रे उपयुज्यते तस्य को अर्थः भवति? परनिमित्तं। परनिमित्तं। अधुना अत्र अवैदिके इतौ नाम इति शब्दपरे सति ओकारः यः विद्यते, किन्तु कीदृशः ओकारः? सम्बुद्धिनिमित्तकः। सम्बुद्धि नाम किं? संबोधनं। संबोधननिमित्तकः यः ओकारः वर्तते, यः शब्दः यस्य अन्ते ओ अस्ति, सः शब्दः प्रगृह्यः भवति। कदा? अवैदिक इति शब्द परे सति। सिंपल है, यदि संबोधन में ओकारांत कोई शब्द आता है, जैसे कि हे विष्णु, तो विष्णु ये शब्द है, संबोधन है, संबोधन के अंत में ओकार है, और उस शब्द के आगे यदि इति ऐसा पद आता है, इति, वो कैसा होना चाहिए? बोलते हैं अवैदिक होना चाहिए। वैदिक और लौकिक ऐसे दो प्रयोग होते हैं ना, तो लौकिक अर्थ में यदि इति शब्द आता है तो उसमें क्या होगा? विकल्प से विष्णु शब्द की प्रगृह्य संज्ञा हो जाएगी। चलो, प्रगृह्य संज्ञा का फल क्या है? तो प्रगृह्या अचिनित्यम नाम किम? संधि कार्यम तत्र न भवति इति अर्थः। अत्र किम? विष्णु इति। अत्र यदि अस्य विष्णु शब्दस्य प्रगृह्य संज्ञा अस्ति चेत् तत्र संधि कार्यम न भविष्यति इति एकः। किन्तु एषा प्रगृह्य संज्ञा एव विकल्पेन अस्ति। प्रगृह्य संज्ञा एव विकल्पेन अस्ति इति कृत्वा तस्य यदा प्रगृह्य संज्ञा नास्ति तदा प्रकृतिभावः अपि न भविष्यति। नाम एकस्मिन् पक्षे किं भविष्यति? अधुना विष्णु प्लस इति किं भवेत्? वदन्तु। रूपाणि प्रदत्तानि, अत्र रूपं
दृष्ट्वा सूत्राणि वदन्तु। भवत्याः अद्यापि ध्वनिः स्पष्टतया न श्रूयते। सरलमस्ति, सन्धिसूत्रम् अस्माभिः पठितं। यणादेशानन्तरं साक्षात् तत् सूत्रं पठितम् आसीत्। अयादि सन्धि। अयादि अयादि आदेशस्य अपि अपवादात्मकम् एकं सूत्रं, न अपवादात्मकं न, विकल्पेन यद् भवति तत् सूत्रं। पाणिनिवर्यः तं ऋषिं स्मरति, एकं ऋषिं। तस्य उल्लेखः अत्रापि अस्ति, अस्मिन् सूत्रे पश्यन्तु। लोपः शाकल्यस्य अस्तु चेत् विष्णु इति अत्र प्रकृतिभावः अस्ति। प्रथमे उदाहरणे अत्र पायिण्टर् द्वारा दर्शयामि। विष्णु इति अत्र प्रकृतिभावः वर्तते। कस्य आधारेण? सम्बुद्धिनिमित्ते यदि ओकारः अस्ति तस्य अनन्तरं यदि लौकिक इति शब्द परिवर्तते, तस्य विष्णु इत्यत्र विद्यमान यः ओकारः तस्य प्रगृह्यसंज्ञा। प्रगृह्यसंज्ञा का फल क्या? प्लुत प्रगृह्य अचिनित्यम्। अनेन सूत्रेण नित्यं प्रकृतिभावः विष्णु इति सन्धिकार्यम् एकस्मिन् पक्षे न भवति। अयं प्रगृह्यसंज्ञा एव विकल्पेन। यस्मिन् पक्षे प्रगृह्यसंज्ञा नास्ति तत्र विष्णु इति इत्यत्र अयादि आदेशः प्राप्नोति। तत् प्राप्ते सति लोपशाकल्यस्य विकल्पेन तत्र लोपं करोति चेत् विष्णु इति, सः अपि विकल्पेन अस्ति इति कृत्वा अपरे पक्षे अयादि आदेश। अत्र प्रकृतिभावः, अत्र लोपशाकल्यस्य, अत्र अयादि आदेश। एवं किं लिखितं? विष्णु इति प्लुतप्रगृह्य अचिनित्यम् इत्यनेन नित्यं प्रकृतिभावः इति अर्थः। अनार्षे इति सूत्रार्थे उक्तः। अनार्षे नाम किम्? अवैदिके। अत्र अनार्षे इति प्रयोगः आसीत्। तस्य अर्थकरणवेलायां तैः किं प्रयुक्तम्? अवैदिके। अनार्षे नाम अवैदिक इति शब्दपर्ये सति सम्बुद्धिनिमित्तक यः ओकारः सः विकल्पेन तस्य प्रगृह्यसंज्ञा भवति अथवा प्रगृह्यः भवति। सः एव सूत्रार्थः मया पुनः अत्र स्थापितः तावदेव। विष्णु इति विष्णव इति अनेन यचोयवायावः प्राप्ते लोपशाकल्यस्य लोपपक्षे विष्ण इति भवति, अयादिपक्षे विष्णविति इति भवति। सरलम्। मय ऊय ओवा इति अग्रिमं सूत्रम्। एतदपि समापयामः, समयः अस्ति अधुना। मयः ऊय ओवा नाम किं? चैनावत् दृश्यते खलु? मयः परस्य विद्यमानः यः ऊय तस्य वकारादेशः वा भवति इति अर्थः। कदा? स्वरे परे सति, अच् परे सति इति अर्थः। मयः परस्य यः उकारः तस्य उकारस्य व इति आदेशः भवति विकल्पेन। कदा? स्वरपरे सति। उदाहरणं किम् उच्यते? किम् उ उक्तम्। किम् उ उक्तम्। तत्र उ इत्यस्य का संज्ञा अस्ति? निपात एका जनां। वस्तुतः उ इत्यस्य निपात संज्ञा वर्तते चादयो सत्वी इति सूत्रेण। पुनः निपात एका जनां इत्यनेन सूत्रेण तस्य प्रगृह्यसंज्ञा भवति। यस्य प्रगृह्यसंज्ञा भवति तत्र प्लुतप्रगृह्या अचिनित्यम्। अनेन सूत्रेण किं प्राप्नोति? प्रकृतिभावः प्राप्नोति। तत्प्राप्ते सति इदं सूत्रं नूतनतया पाणिनिवर्यः आरब्धं करोति। अस्य सूत्रस्य आरम्भः अभूत्। आरम्भसामर्थ्यात्
पुनः अस्य यदि सूत्रं पाणिनिना पठितं चेत् तस्य किमपि प्रयोजनमस्ति। किं प्रयोजनम् उच्यते? मय उयवो वा यद्यपि प्रकृतिभावः प्राप्तः आसीत् किन्तु विकल्पेन तत्र किं करणीयं? वकारादेशो करणीयः, वकारादेशः करणीयः इति अर्थः। यत् किं भविष्यति? किम् इत्यत्र उकारः आसीत्, तस्य उकारस्य स्थाने वकारः आदेशः भवति। अधुना किं व अग्रे उक्तम् इति शब्दः अस्ति, सर्वं यदि संयुक्तवर्णं यदि कुर्मः चेत् किम् उक्तम् इति वकारपक्षरूपं भवति। अस्तु, यदा प्रकृतिभावः एव भवति, नाम यदा सन्धिकार्यं न भविष्यति, तत्र किम् उ प्लस् उ सन्धिकार्यं न भविष्यति, तथैव अवशिष्यते। अत्र द्वितीयं यद् उदाहरणं तैः प्रदत्तं, तत्र का तत्र एतद् क्रमः वर्तते, उकारस्य निपातसंज्ञा। कस्मात्? सः चादिगणे पठ्यते। चादिगणे पठ्यमानानां शब्दानां चादयो सत्वे इति सूत्रेण निपातसंज्ञा भवति। निपातसंज्ञकेषु यः आङ्वर्जः एकाच् वर्तते, यस्मिन् शब्दे एक एव स्वरः यस्मिन् शब्दे वर्तते, तस्य निपात एका जनाङ् इति सूत्रेण प्रगृह्यसंज्ञा भवति। अधुना अस्य उकारस्य पश्यन्तु, उकारस्य चादिगणे सः पठ्यते, पुनः सः प्रगृह्यसंज्ञां लभते। प्रगृह्यसंज्ञायाः फलं किम्? अधुना प्लुतप्रगृह्य अचिनित्यम्। एतद् विकल्पेन किमु उक्तम्? अत्र प्रकृतिभावः विकल्पेन भवति, तावदेव। अत्र किमपि प्रष्टव्यं नास्ति? एतत् समापयामः वा? अद्य बहु भवति खलु? अस्तु, शनैः शनैः गच्छामः। पुनः अहं लघुसिद्धान्तं साक्षात् दर्शयामि। ओत् इति सूत्रम् अस्माभिः पठितम्। ओत् नाम किम्? ओत् यस्य अन्ते विद्यते तादृशः शब्दः, तादृशः निपातः, तस्य का संज्ञा? प्रगृह्य इति संज्ञा भवति। उदाहरणं किम्? अहो, अहो इति निपातः वर्तते, चादिगणे सः पठ्यते। भवन्तः यदा समयं प्राप्नुवन्ति तदा पश्यन्तु, चादिगणे सः पठितः अस्ति। अस्तु, तस्य अन्ते ओकारः अस्ति चेत् तस्य का संज्ञा भवति? प्रगृह्य इति तस्य संज्ञा भवति। प्रगृह्य संज्ञा का फल क्या होता है? प्लुत प्रगृह्य अचिनित्यम्। इदं चतुर्थं सूत्रम् आसीत्। कस्य कृते? प्रगृह्य संज्ञायाः कृते। प्रगृह्य संज्ञा विधायकम् इदं चतुर्थं सूत्रम्। अस्तु, अग्रिमं सूत्रं सम्बुद्धौ शाकल्यस्य तावनार्षे इति सूत्रम्। सम्बुद्धिनिमित्तकः यदि ओकारः वर्तते, तस्मात् ओकारात् अनन्तरं यदि इति शब्दः आयाति चेत् तत्र विकल्पेन प्रगृह्यत संज्ञा भवति। कस्य? ओकारस्य। अधुना ओकारः यः, तस्य प्रगृह्यसंज्ञा कृतश्चेत् यस्य प्रगृह्यसंज्ञा अस्ति तत्र किं करणीयं? प्रकृतिभावः, प्लुतप्रगृह्यः अचिन्त्यम् इत्यनेन। अस्तु, चेत् विष्णु इति प्रथमम् उदाहरणं प्रकृतिभावस्य। विष्ण इति इदम् उदाहरणं पञ्च इति टिप्पणी दत्ता वर्तते, तत्र पठामः किं लिखितं। शाकल्यमते प्रगृह्यसंज्ञायां सत्याम् अपि मतान्तरे तद् अभावे अवादेशे तत्र एतन्मते वलोपः भवति। नाम किं? शाकल्यमतानुसारं यद्यपि तत्र प्रगृह्यसंज्ञा वर्तते, तथापि यस्मिन् पक्षे प्रगृह्यसंज्ञायाः अभावः तत्र वलोपः करणीयः, लोपशाकल्यस्य इति सूत्रेण। अस्तु, विष्णविति अत्र तु अयादि आदेशः साक्षात्। मय उयवो वा इति सूत्रं। मयः परस्य यः ऊयः, तस्य विकल्पेन वो इत्यस्य अर्थः वकारादेशः भवति, किन्तु कीदृशः भवति? विकल्पेन भवति इति अर्थः।
वा शब्दस्य अर्थः विकल्पः इति भवति। किन्तु कदा तस्य पुरतः अचि भवेत्, निमित्तमस्ति अच्। हा? आदेशः कः? वकारादेशः। तस्य वकारादेशस्य उदाहरणं किमु उक्तम् इति। टिप्पणी अत्र पूर्वत्र ओके तत्तु अधिकं क्लिष्टतां भविष्यति तत्र। किमु उक्तं? यस्मिन् पक्षे प्रगृह्यसंज्ञा भवति तत्र तु प्रकृतिभावः। किमु उक्तम् इति। अन्तिमम् उदाहरणम् अद्य इको असवर्णे शाकल्यस्य रस्वस्य इति न पठितं खलु अद्य? न, एतत् सूत्रं न पठितम्। एतत् श्वः समापनीयम्। अस्तु, श्वः मेलिष्यामः वा वयं? श्वः न खलु? No, मम पर अन्यवर्गः अस्ति। परश्वः चलति। परश्वः खलु रूपाजी? फ्रैडे। परश्वः फ्रैडे। ओके, अद्य समापनीयम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। इदं प्रकरणं समाप्तिं यास्यति। अग्रिमं प्रकरणं सरलं वर्तते, विसर्गसन्धिप्रकरणमपि सरलं वर्तते। अस्तु, गुढीपाडव्याच्या हार्दिक हार्दिक शुभेच्छा। थैंक यू सर, आपको भी। जी, वर्षाच्या हार्दिक शुभेच्छा। हार्दिक हार्दिक शुभेच्छा नववर्षाच्या। हाँ ठीक है जी, मिलते हैं परसों। हरि ओम, प्रणाम।